நடராஜருடைய அபிஷேகம் பார்க்க பார்க்க அடுத்த ஜென்மம் வராது. श्री शिव श्री शिवानाथ श्रीमान् श्रीपति पूजितः शिवङ्करः शिवधरः शिष्टहृष्टः शिवागमः अखण्डानन्दचिद्रूपः परमानन्दताण्डवः अपस्मजन्यस्तवादः कृत्तिवासाः कृपाकरः कालीवादः प्रियः कालः कालातीतः कलाधरः कालनेता कालहन्ता कालचक्रप्रवर्तकः कालज्ञः कामदः कान्तः कामारिः कामपालकः कल्याणमूर्तिः कल्याणी रमणः कमलेक्षणः कालकण्ठः कालकालः कालकूटविशासनः ॐ कैलासशिखरे रम्ये रत्नसिंहासने स्थितम् शङ्करम् करुणामूर्तिम् प्रथितम् शङ्करम् करुणामूर्तिम् प्रणम्य परयामुदा विनजावनता भूत्वा पप्रच्छ परमेश्वरी भगवन् भव सर्वज्ञ भवतापहराम्यया त्वत्तः श्रुतम् महादे परयामुदा विनजावनता भूत्वा पप्रच्छ परमेश्वरी ॐ அடுத்த ஜென்மம் வராது.